परमो धर्मः श्रुत्युक्तः स्मार्त एव च। तस्मादस्मिन् सदा युक्तो नित्यं स्यादात्मवान् द्विजः। सद्वृत्ति साधनरताः सम्यक् दृष्टिं सम्यक् बोधं च सम्प्राप्य प्रकाशं प्राप्यमाणाः प्रियाः दर्शकाः नमस्काराः। अहमस्मि लता वशिष्ठः, मया च सह अस्ति मम सहयोगी गवीश द्विवेदी। मत्पक्षतः अपि सादरं नमः प्रियेभ्यः संस्कृतानुरागिभ्यः भवद्भ्यः दर्शकेभ्यः। लते, कार्यारम्भे मङ्गलसूचकानि हि भवन्ति साहित्यग्रन्थेषु समुद्धृतानि सुभाषितानि। समीचीनं भाषते। दर्शकाः, कार्यक्रमस्य समारम्भे तावत् मङ्गलं, ज्ञानप्रदं, प्रेरकं च सुभाषितमेव इह प्रस्तुमः। श्रद्धानः शुभां वेद्यां हीनादपि समाप्नुयात् सुवर्णमपि चामेध्याददीता विचारयन्। अधम व्यक्ति के पास उत्तम विद्या हो तो उसे श्रद्धा पूर्वक ग्रहण करना चाहिए, और सोना यदि अपवित्र स्थान पर भी पड़ा हो तो उसे बिना हिचकिचाहट उठा लेना ही उचित बताया गया है। If a noble knowledge resides with an ignoble person, it should still be received with reverence, just as gold, even when lying in an impure place, is worth picking up without hesitation. शोभनं सुभाषितं विद्यायाः महत्त्वं सविशेषं ख्यापयति। उक्तमपि स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। साधु, विद्यार्जने सततं संलग्नाः, विद्यायाः व्यावहारिके प्रयोगे रताः विद्वज्जनाः। कार्यक्रमे अधुना समयः अस्ति सप्ताहावधौ संकलितानां प्रमुखघटनाक्रमाणां प्रसारणस्य। विद्यायाः व्यावहारिकप्रयोगपुरस्सरं देशविदेशेषु सप्ताहावधौ आचरितानां घटनाक्रमाणां प्रदर्शनार्थं सरामः कार्यक्रमस्य अग्रिमं प्रवाहिवार्ता प्रभागं प्रति। प्रधानमंत्री नरेंद्र मोदी नवदिल्ली स्थिते विज्ञान भवने जैनाचार्यस्य विद्यानंद महाराजस्य शतवर्षपूर्ति समारोहस्य समुद्घाटनं समाचर्य उपस्थितं जनसमूहं सम्बोधितवान्। वर्षपर्यन्तं समायोजयिष्यमाणस्य कार्यक्रमस्य एतस्य उद्देश्यं जैनधर्मस्य आध्यात्मिक गुरोः समाजसुधारकस्य च आचार्य विद्यानंद महाराजवर्यस्य सन्देशप्रसारणम् अस्ति। नवदिल्ली स्थिते विज्ञान भवने सूक्ष्म लघु मध्यमोद्यम मंत्रालयद्वारा अन्ताराष्ट्रिय सूक्ष्म लघु मध्यमोद्यम दिवसम् उपलक्ष्य आयोजिते कार्यक्रमे मुख्यातिथित्वेन सम्मिलिता राष्ट्रपति पदासीना द्रौपदी मुर्मुः अन्ताराष्ट्रिय सूक्ष्म लघु मध्यमोद्यम क्षेत्रे महिलानां योगदानं प्रशंसितवती। चीन देशस्य किंगदाओ इत्यत्र आयोजिते एसीओ इत्याख्ये शंघाई सहयोग संघटन देशानां रक्षामन्त्रिणाम् उपवेशने रक्षामन्त्री राजनाथ सिंहः आतंकवादं विरुध्य भारतपक्षतः कठोर सन्देशं प्रकाशितवान्। असौ स्पष्टं कथितवान् यत् भारतम् आतंकवादिनां शरणस्थलानां विनाशाय कथमपि संकोचं नैव करिष्यति। निर्वाचनायोगः बिहारराज्ये आगामि विधानसभा निर्वाचनम् आलक्ष्य मतदातृसूचेः पुनरीक्षणाभियानं समारब्धवान्। अभियानमिदं निर्वाचनायोगस्य निर्देशानुसारं जुलै मासस्य प्रथमं दिनाङ्कं यावत् सञ्चालयिष्यते। भारतीयान्तरिक्षयात्री शुभांशु शुक्लः एक्सियोम 4 इत्याख्यम् अभियानम् उद्दिश्य अन्तरिक्षयात्रायां गतः। हंगरी, पोलैंड, संयुक्तराज्यामेरिकान्तरिक्षयात्रिभिः सहकृतः शुभांशु शुक्लः 14 दिनानि यावत् अन्ताराष्ट्रियान्तरिक्षस्थात्रे वैज्ञानिकं प्रयोगं करिष्यति। नेपाल देशस्य राजधान्यां काठमाण्डु इत्यत्र समायोज्यमानस्य 19 विश्व संस्कृत सम्मेलनस्य भव्य उद्घाटनसत्रे नेपाल देशस्य राष्ट्रपतिः रामचन्द्र पौडेलः मुख्यातिथित्वेन सहभागितां कृतवान्। विश्व संस्कृत सम्मेलने एतस्मिन् भारतं समेत्य विभिन्नानां देशानां संस्कृत विद्वांसः, शोधार्थिनः, संस्कृतानुरागिणः च सोत्साहं सहभागितां समाचरन्। भगवतः जगन्नाथस्य भव्या दिव्या च रथयात्रा पुरी नगरे समायोज्यते। आषाढ शुक्ल द्वितीयातः समारभ्य 9 दिनानि यावत् समायोज्यमानायाम् एतस्यां रथयात्रायां भगवान् जगन्नाथः भ्रात्रा बलभद्रेण, भगिन्या सुभद्रया च सह रथे समारुह्य भक्तैः सह नगरभ्रमणं करोति। मान्यतानुसारं भगवतः रथं यो हि श्रद्धालुः स्पृशति सः पुण्यं मोक्षं भगवतः विशेषकृपां च प्राप्नोति।
प्रख्यातः भारतीय शत्रुञ्जय क्रीडकः आर् प्रज्ञानन्दः उज्बेकिस्तान् मास्टर्स् इत्येतस्यां प्रतियोगितायां जयं समर्ज्य वैश्विकमानाङ्के चतुर्थक्रमिकः क्रीडकः संवृत्तः। वीक्षकाः, प्रवाहिवार्तासु यथा श्रुतमेव भवद्भिः यत् नेपालदेशे विश्वसंस्कृतसम्मेलनं सोत्साहं समाचर्यमाणमस्ति, यत्र जगतः विभिन्नेभ्यः देशेभ्यः समागताः संस्कृतानुरागिणः संस्कृतस्य तत्त्वं ख्यापयन्तः सन्ति। एतत्तु सम्यक्, परं संस्कृतसम्मेलनविषये एतावती सूचना दर्शकानां कृते नैव पर्याप्ता। निश्चयेन। तावत् विश्वसंस्कृतसम्मेलने एतस्मिन् किम् अस्ति विशिष्टं समायोज्यमानम्, अथ कथम् एतत् सम्मेलनं वैश्विकपटले संस्कृतस्य संस्कृतत्वं प्रदर्शयति, किं च अस्ति एतस्य ऐतिह्यम् इत्येतत् सर्वमपि ज्ञातुम् अवलोकयन्तु वृत्तविशेषम् एतम्। भारतीय दिव्य कला लसिता समृद्धा विज्ञान सिद्धा स्वयं श्रेष्ठा च इयं हि अलौकिक संस्कृत भाषा अनारतं प्रवहति। अस्याः भाषायाः साहित्य दर्शन वेदादिगतानाम् अद्भुत रत्नानां सर्वविधोन्नयनार्थं चर्चार्थं प्रासंगिकतावबोधाय च अन्ताराष्ट्रिय संस्कृताध्ययन समवायेन सुविख्यातं विश्व संस्कृत सम्मेलनं 3 वर्षाणाम् अनन्तरं समायोज्यते। प्रप्रथमतया सम्मेलनं तावत् 2097-तमे वर्षे दिल्ल्याः विज्ञानभवने आयोजितमासीत्। तदा सम्मेलनाध्यक्षः आसीत् डॉक्टर रङ्गनाथन वर्यः। तत्रैव वस्तुतः प्रथम विश्व संस्कृत सम्मेलनरूपेण एतस्य सम्मेलनविशेषस्य नामकरणं जातमासीत्। ततः च इटली, फ्रांस, जर्मनी, संयुक्तराज्यामेरिका, ऑस्ट्रेलिया, थाईलैंड, कनाडा प्रभृति देशेषु विश्व संस्कृत सम्मेलनं भव्यतया यथाक्रमं यथाकालं च आयोजितम्। प्रत्येकं पञ्चमं सम्मेलनं भारते आयोज्यते इति विशेषः। तावत् ऐषमः 19क्रमिकं विश्व संस्कृत सम्मेलनं प्रवर्तमानमस्ति नेपालदेशस्य राजधान्यां काष्ठमण्डपे। जून मासस्य 26 दिनाङ्कतः समारभ्य 30 दिनाङ्कं यावत् प्रवर्तमाने एतस्मिन् सम्मेलने विश्वस्य नानाभागेभ्यः विद्वांसः, प्राध्यापकाः, शोधकर्तारः च सन्ति समवेताः। विश्व संस्कृत सम्मेलनस्य उद्घाटकत्वेन नेपालदेशस्य राष्ट्रपतिः रामचन्द्र पौडेलः तत्र समुपस्थितः आसीत्। असौ स्वीय भाषणे संस्कृत श्लोकान् उद्धरन् नेपालदेशेन सह संस्कृत सम्बन्धं ख्यापितवान्, अथ संस्कृतस्य महात्म्यमपि विज्ञापितवान्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। तत्रैव नेपालदेशस्य संस्कृति मन्त्री बद्रीप्रसाद पाण्डेयः अपि संस्कृतभाषायां स्ववक्तव्यम् उपस्थापयत्। भवद्भिः अत्र नेपालदेशे अधुनापि वैदिकसंस्कारस्य विविधसंस्कृतीनां च दिव्यानुभूतिः प्राप्तुं शक्यते इति मे विचारः। तत्र कार्यक्रमावधौ प्रतिभागिषु अत्यन्तम् उत्साहः दृष्टिङ्गतः। सर्वेपि स्वाभिप्रायं संस्कृतविषयकम् उपस्थापयन्। योगाभ्यासेन आसनानाम् अभ्यासेन यद् पेन्क्रियास् वर्तते, डीजनरेट् सेल् ये सन्ति ते रीजनरेट् भवन्ति। तथा च मधुमेहस्य निवारणमपि भवति। अस्माकं पार्श्वे एविडेंस प्रमाणाः अपि सन्ति। मेरे विश्वविद्यालय में हायर स्कूल ऑफ इकोनॉमिक्स तो संस्कृत और हिंदी पढ़ी, इसलिए मुझे ये तो बहुत मज़ेदार एक्सपीरियंस वहाँ आना, इसलिए मैं वहाँ तो पार्टिसिपेट किया। संस्कृतेन सह संस्कृतेः सम्पोषकभूतं भारतीय ज्ञानपरम्परा संवर्धकम् एतत् सम्मेलनं यशस्विताम् आप्नुयात्, अथ विश्वस्मिन्नपि संस्कृतविद्यायाः किं वा भाषायाः माहात्म्यं प्रसारयेत्।
संस्कृतज्ञाः येऽपि सन्ति ते प्रेरिताः भूत्वा तत्र विदेशेषु अपि न केवलं भारते अपि तु विदेशेषु अपि संस्कृतस्य प्रसारम् इतोपि कर्तुं सिद्धाः भविष्यन्ति। तावत् अहं विश्वसंस्कृतसम्मेलनस्थलात् दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, DD न्यूज़। वृत्तविशेषः नेपालदेशे संस्कृतमयं समद्भुतं वातावरणं प्रदर्शयति। आम्, समीक्षकाः भारतस्य प्रतिष्ठाद्वयस्य प्रतिष्ठापनार्थं कथमेतत् विश्वसंस्कृतसम्मेलनं महत्त्वमाधत्ते? अथ संस्कृतक्षेत्रे संस्कृतस्य उत्कर्षेण भारतस्य उत्कर्षताद्योतकानि कथं विधानि कार्याणि देशविदेशेषु वा समाचर्यमाणानि सन्ति इति ज्ञातुं साम्प्रतं सन्निहितः अस्ति साक्षात्कारप्रभागः। वीक्षकाः, साक्षात्कारप्रभागे एतस्मिन् विश्वसंस्कृतसम्मेलनस्थलात् ससंस्कृतं संवादं साधयितुम् अस्माकं सहयोगिना डॉक्टर नारायणदत्तेन सह संयुक्तः भवति केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडी वर्यः। प्रियदर्शकाः, नमस्काराः। अद्य तावत् 49 विश्वसंस्कृतसम्मेलनस्य अनुषङ्गेण कश्चन विशिष्टः अतिथिः अस्मत् समक्षं समुपस्थितः, यः संस्कृतापर्यायभूतः सन् वस्तुतः संस्कृतश्रियः संवर्धकः इत्येवम् अखिले अपि जगति सर्वैः वस्तुतः तत्र ज्ञायते। अहं तावत् कुलपतिवर्यान् तत्र श्रीनिवास वरखेडीवर्यान् प्रति सश्रद्धं नमनाञ्जलिं पुरस्करोमि, अथ स्वागतं करोमि वार्तावल्याः कार्यक्रमे। नमस्करोमि महोदय। मम प्रथमः प्रश्नः यत् यतोहि विश्वसंस्कृतसम्मेलनस्य समायोजकेषु भवदीया तत्र संस्था विशिष्टा अन्यतमा, तर्हि अहं ज्ञातुकामः अस्मदीयदर्शकेभ्यः यत् विश्वसंस्कृतसम्मेलनस्य इतिहासः कः, अथ उद्देश्य जातं किम् इति विशिष्टम्। दूरदर्शन दर्शकेभ्यः प्रणामाः। महोदय, भवता अस्मिन् प्रसंगे सुष्ठु पृष्टं। यद्यपि अन्ताराष्ट्रीय संस्कृत समवायः 1972 वर्षे संस्थापितः, एवं 50 वर्षाणि अभूवन्। एवं यद्यपि पूर्वम् एषा संस्था अन्यनाम्ना प्रथिता आसीत्, इंटरनेशनल कांग्रेस ऑफ ओरिएंटलिस्ट इति नाम्ना, एवं प्राच्यविद्या संस्था रूपेण आसीत्। स च समवायः क्रमशः विलुप्तः अभवत्। एवं तस्मिन् काले प्यारिस् नगरे एषः निर्णयः स्वीकृतः। भारतवर्षे प्रथमवारमेव इदं सम्मेलनम् आयोजितं। तदानीं भारतसर्वकारेण यूनेस्को द्वारा एनं प्रस्तावं स्वीकृत्य सम्मेलनम् आयोजितं। सम्मेलनात् अनन्तरं राष्ट्रीयसंस्कृतसंस्थानस्य सहयोगेनैव अन्ताराष्ट्रीय संस्कृतसमवायः संस्थापितः। एवं तदानीं डॉक्टर वी राघवन् महाशयः अध्यक्षः आसीत्। तदनन्तरं RN दाण्डेकर महोदयाः आसन्। तदनन्तरं च राष्ट्रीयसंस्कृतसंस्थानस्य पूर्वनिदेशकाः बहवः, RK शर्माणः, कुटुम्बशास्त्रिणः, एवं क्रमशः अस्माकं संस्थायाः सहयोगेनैव ते निदेशकाः अत्र अध्यक्षाः अपि विराजन्। एवं वस्तुतः उद्देश्य जातं किं तत्र? यथा पूर्वं तु सत्राणां तथा संख्या अधिका नासीत्, इदानीं यथा भवद्भिः पूर्वमपि विज्ञापितं यत् अनेकानि सत्राणि आयोज्यन्ते, एतद्द्वारा वस्तुतः उद्देश्यं प्रसृतं बहु किमपि। वस्तुतः 50 वर्षेषु बहूनि परिवर्तनानि समायातानि। एवं आदौ 5 सत्राणि आसन्। केवलं संस्कृतवाङ्मयस्य तदीय योगदानस्य, आधुनिककाले ये च नूतनाः विद्वांसः आगताः तेषां योगदानम् इत्यादिषु विषयेष्वेव आसीत्। क्रमशः यथा यथं नूतनक्षेत्राणि आगतानि, उदाहरणरूपेण आर्कियोलॉजी, हिस्ट्री, एवमेव सङ्गणकभाषाविज्ञानम् इत्येवं रूपेण नाना विषयाः यथा यथं प्रविष्टाः, तेषु विषयेषु तज्ञाः एतेषु क्षेत्रेषु यानि कार्याणि समभूवन् तेषां संयोजनाय नूतनसत्राणि योजितानि। अधुना 28 सत्राणि सम्मेलने भवन्ति। अखिले अपि जगति यदा संस्कृत बन्धुत्वं नाम बन्धूनां या संख्या
सा कथम् अत्र नाम परिभाव्यते? महोदय, वस्तुतस्तु संस्कृतं न कस्यापि प्रदेशस्य भाषा, सत्यं समग्रस्य विश्वस्यैव भाषा इति अधुना वयं पश्यामः। अत एव नानाराष्ट्रेषु संस्कृतं प्रति आकृष्टाः विद्वांसः, संस्कृतमधीयानाः, संस्कृतविद्याञ्च अधीयानाः विलसन्ति। अतः गतवर्ष यदि वयं पश्यामः, शतकद्वयस्य इतिहासं यदि पश्यामः, इंडोलॉजी नाम्ना, संस्कृतोलॉजी नाम्ना अथवा संस्कृताध्ययन नाम्ना च जगति सर्वत्रापि सर्वेषु देशेषु सर्वेषु विश्वविद्यालयेषु नाना संस्थासु संस्कृताध्ययनं प्रवर्तते। तत्र सर्वत्रापि संस्कृतं भाषारूपेणापि विद्यारूपेणापि उभयथापि अधीयते। जानाम्यहं तत्र संस्कृतभाषिणः न्यूनाः, परन्तु संस्कृतज्ञाः बहवः। एवं सत्यं। विश्वस्मिन् विश्वे न कापि एतादृशी एका भाषा नास्ति यद्विषये सर्वेषु राष्ट्रेषु अध्यायिनः सन्ति इति कस्यापि भाषायाः एतन्माहात्म्यं नास्ति। सत्यं। यथा भवता इदानीमेव उक्तं यत् इंडोलॉजी, इंडिक्स स्टडीज अथवा साउथ ईस्ट एशियन स्टडीज एवं विधानि नामानि संस्थानां वस्तुतः भवन्ति। भवदीयः विश्वविद्यालयः, केन्द्रीयः संस्कृतविश्वविद्यालयः अखिले अपि जगति संस्कृतप्रसारार्थं वस्तुतः कार्यरतः। तर्हि अहं ज्ञातुकामः यत् एतैः नाम संस्थानैः सह नाम आत्मानं संयोज्य भवदीयविश्वविद्यालयस्य कश्चन विशिष्टः प्रकल्पः नाम अखिलजगत् समक्षं तत्र विशेषतया आगच्छेत्। एवं यद्यपि भारतसर्वकारस्य प्रतिनिधिसंस्थारूपेण केन्द्रीय संस्कृतविश्वविद्यालयस्य दायित्वं वर्तते, न केवलं भारते अपि तु भारतात् बहिरपि ये संस्कृताध्ययिनः तेषाम् आनुकूल्यं कल्पनीयमिति। नाना राष्ट्रेषु संस्कृताध्ययन विस्ताराय अपि वयं कार्यरताः स्मः। अधुना लण्डन् नगरे ऑस्ट्रेलिया, अमेरिका, दुबै, मॉरिशस्, विशिष्य दक्षिण एशिया राष्ट्रेषु, अधुना आग्नेय राष्ट्रेषु अपि थाईलैंड, बाली इत्यादिषु अपि वयं व्यापृताः। अस्माकं ऑनलाइन शिक्षणमुखेन 27 राष्ट्रेषु वयं व्यापृताः। मुख्यरूपेण वयम् अन्याभिः संस्थाभिः सह अपि कार्यरताः स्मः। वयमेव साक्षादपि कार्यं कुर्वाणाः। विशिष्य इदानीं दक्षिण एशिया राष्ट्रेषु वयम् अस्माकं केन्द्राण्येव स्थापयामः इति संकल्पेन अग्रे गताः स्मः। कार्यं प्रवर्तते, विचाराधीनमस्ति। यथा लण्डन् नगरे अचिरादेव नाम वर्षाधिकः समयः नाम अतीतः स्यात्, तत्र नाट्यम् अपि तत्र मञ्चितमासीत्। तत्र तेषां कार्यक्रमाणाम् अथवा ईदृशानां प्रकल्पानां कियत् साफल्यं भवान् परिपश्यते? पश्यतु, लण्डन् नगरे यदा अस्माकं दलेन नाट्यम् अभिनीतं, संस्कृतनाटकं किञ्चित् अभिनीतं, 25 वर्षाणाम् अनन्तरम् एकं नाटकं तादृशम् अभिनीतम् इति तत्रत्याः कथयन्ति। ततः पूर्वं किम् आसीत्? तत्र प्राचीनकाले एकं नाट्यम् एवम् अभिनीतमासीत् भारतीयविद्याभवने एव। तदनन्तरकाले 20 वर्षाणि यावत् केनापि गणेन तत्र गत्वा नाटकं, संस्कृतनाटकं नाभिनीतमासीत्। प्रथमवारम् अभवत्। तत्रत्य जनाः चकिताः अपि जाताः, उत्साहिताः अपि जाताः। वस्तुतः भवदीये अध्यक्षे केन्द्रीय संस्कृतविश्वविद्यालयेन नाम नूतनानि केन्द्राणि बहूनि उद्घाटितानि सन्ति, प्रासङ्गिकानि यानि, यथा युगं, यथा नाम विधिकेन्द्रं स्यात् वा तत्र सिविल् सेवा इति नाम इत्येतदर्थं यत् केन्द्रं स्यात् वा, IKS इति केन्द्रं वा स्यात्, तथाविधम् एव तत्र केन्द्रान्तरं नाम उद्घाटितं स्यात् भवदीये अध्यक्षे इतोपि। अन्ताराष्ट्रियस्तरेपि वयं चिन्तयन्तः स्मः। तत्र अनेकेषु देशेषु केन्द्राणि उद्घाटितानि भवेयुः इति तदर्थं विचारः प्रवर्तते। इदानीम् अधुना तावत् वयं चिन्तयामः भारतम् एव केन्द्रं स्यात् अध्ययनस्य। तद्दिशि नाशिक नगरे अस्माकं नूतनः परिसरः, यत्र आयुर्वेदाध्ययनकेन्द्रमपि अस्माभिः आरप्स्यते। एवमेव कलाकेन्द्रमपि, अर्थात् फैन् आर्ट्स् इत्यत्र विशिष्य गान्धर्वविद्याकेन्द्रमित्यपि अस्माभिः इदानीं पुनः काचन विद्याशाखा एव आरप्स्यते।
गान्धर्वविद्याशाखा एव आरप्स्यते। एवम् अन्येषु क्षेत्रेषु विचारः प्रवर्तते। शनैः शनैः अस्माकं छात्राः वृत्तिपराः यथा भवेयुः, अन्ताराष्ट्रीयस्तरे राष्ट्रीयस्तरे च ते लक्षिताः भवेयुः, तदर्थं प्रयासाः विधीयन्ते। एवं भवदीय विश्वविद्यालयस्य येऽपि आधुनिकाः ये छात्राः ते नाम जनसञ्चारमाध्यमेषु बहु सक्रियाः। अहम् अपि तत् क्षेत्रसम्बद्धः अत एव प्रष्टुकामः यत् जनसञ्चारसम्बद्धं केन्द्रमपि अचिरात् नाम भवत् मनसि यद्यपि वस्तुतः संस्कृतं केन्द्रीकृत्यैव यत्किमपि करणीयं चेत् तत्र बहु आयाससाध्यञ्च वर्तते इदं कार्यं। परन्तु अवश्यमेव यदि प्रेक्षकाणां संख्या वर्धते, संस्कृतविषये किमपि करणीयमित्यस्ति, तद्विषये वयं कथं कुर्मः, केन रूपेण कुर्मः इति विचारः प्रवर्तनीयो वर्तते। तावत् बहुशः धन्यवादाः। मन्ये अस्मदीयाः येऽपि दर्शकाः सन्ति ते सर्वे अपि नाम कृतकृत्याः अनुभवेयुः यत् कथं कश्चन तत्र संस्कृतज्ञः आधुनिकः सन् नाम जगत्समक्षं संस्कृतं प्रदर्शयितुम् अर्हः इति। तावत् अहं पुनरपि अत्र भवते धन्यवादान् समर्पयामि। नमश्च करोमि भवन्तः। भवतेपि धन्यवादाः। संस्कृतेन एव भारतस्य समृद्धिः, संस्कृतेन एव भारतस्य प्रतिष्ठा। एतदर्थं सकले अपि संसारे संस्कृतसम्प्रसारः आवश्यकः इत्येवं सविशेषं ख्यापितवान् कुलपतिवर्यः। समुचितम्। दर्शकाः कार्यक्रमस्य अग्रिमं प्रभागं सोत्साहं प्रतीक्षन्ते भवन्तः इति जानीमः वयम्। प्रतीक्षन्ते खलु? तर्हि कथं विलम्बः? वीक्षकाः, साम्प्रतं सत्वरं प्रस्तूयते लयतालध्वनिसंवलितः संस्कृतसङ्गीतनिर्झरी क्रमः। मनोहारिणी प्रस्तुतिः। संगीतेन एव संस्कृतसाहित्यं पूर्णतां प्राप्नोति। संगीतेन मनसि नूतनता समायाति। परं समयबद्धाः वयं संगीतप्रवाहम् अत्रैव अवरोद्धुं बाधिताः। तावत् दर्शकाः, अद्यतनाङ्कस्य समापनात् प्राक् अस्माभिः सविशेषं स्मार्यन्ते भवन्तः यत् भवतां प्रिया वार्तावली शीघ्रमेव 500 अङ्कान् प्रपूरयिष्यति। तदर्थम् अस्माभिः भवतामपि सहभागिता प्रतीक्ष्यते। एतदनु वार्तावली कार्यक्रमेण संयुक्ताः सन्तः कार्यक्रमविषये स्वीयाः प्रतिक्रियाः अवश्यं प्रेषयन्तु, संस्कृतं च प्रसारयन्तु। यतोहि समग्रमपि भारतीयं वाङ्मयं संस्कृतमाश्रित्य एव प्रतिष्ठते, यस्य प्रमुखः उद्घोषः अस्ति अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। नमो नमः। नृत्यं मधुरं सत्यं मधुरम्।